इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। सर्वकारेण केन्द्रसर्वकारस्य कर्मचारिभ्यः निवृत्तिकाभोगिभ्यश्च अष्टमवेतनायोग गठनस्य सहमतिः प्रकटिता। भारतीयान्तरिक्ष अनुसन्धान संगठनेन अद्य स्पेडेक्स अभियानान्तर्गतं चेजर टार्गेट उपग्रहयोः डॉकिंग इति साफल्यपूर्वकं सम्पूर्य ऐतिह्यं रचितम्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य राष्ट्रपति भवने सिंगापुरस्य राष्ट्रपतेः थर्मन षण्मुगरत्नम इत्यस्य औपचारिकं स्वागतं विहितवती। भारतेन गजायां बन्धकानां मुक्तेः युद्धविरामस्य च घोषणायाः स्वागतं कृतम्। अपि च ऑस्ट्रेलिया देशस्य ओपन टेनिस क्रीडायां भारतस्य एन श्रीराम बालाजी स्वकीयस्य मैक्सिकन सहयोगिना मिगुएल एंजेल रेस वरेला इत्यनेन साकं पुरुषयुगलस्य द्वितीये पर्याये प्रविष्टवान्। अथ वार्ताः विशदीकृत्य। सर्वकारेण केन्द्रसर्वकारस्य कर्मचारिभ्यः निवृत्तिकाभोगिभ्यश्च अष्टमवेतनायोग गठनस्य घोषणा कृता। अस्मिन् विषये केन्द्रीय सूचना एवं प्रसारण मन्त्री अश्विनी वैष्णवः नवदिल्ल्यां घोषणां कृतवान्। मन्त्रिणा कथितं यत् सप्तम वेतनायोगस्य कार्यकालः 26-2000 वर्षे समाप्तिमेष्यति। तेनोदीरितं यत् आयोगाध्यक्षस्य एवं द्वयोः सदस्ययोः नियुक्तिः अचिरादेव करिष्यते। केंद्र सरकार के सभी कर्मचारियों के लिए 8th सेंट्रल पे कमीशन को मंजूरी दे दी है। 8th सेंट्रल पे कमीशन 1947 से अब तक 7 पे कमीशन हुए और प्रधानमंत्री जी ने एक रेगुलर रिदम के साथ पे कमीशन बनाने का जो एक संकल्प लिया है, उसके हिसाब से 2016 में लास्ट पे कमीशन 7th पे कमीशन स्टार्ट हुआ था, तो 2026 में इसका टर्म कंप्लीट होता है। उससे वेल बिफोर 2025 में 8th पे कमीशन स्टैब्लिश करने से सफिशिएंट टाइम मिलेगा सो दैट द रिकमेंडेशंस कैन बी रिसीव्ड वेल बिफोर द कंप्लीशन ऑफ द पीरियड ऑफ 7th पे कमीशन। भारतीयान्तरिक्ष अनुसन्धान संगठनेन अद्य स्पेडेक्स अभियानान्तर्गतं चेजर टार्गेट उपग्रहयोः डॉकिंग इति साफल्यपूर्वकं सम्पूर्य ऐतिह्यं रचितम्। अमेरिका रूस चीन देशानन्तरं स्वदेशी रूपेण विकसितस्य डॉकिंग प्रविधेः उपयोगं विधाय भारतं चतुर्थदेशत्वेन स्वनामाङ्कनं कारितवान्। अन्तरिक्षक्षेत्रेषु चालकदलाभियानेषु च अयं प्रविधिः महत्वपूर्णः वर्तते। इसरो अध्यक्षेण डॉ वी नारायणन इत्यमुना अवसरेऽस्मिन् कार्यकर्तृभ्यः शुभकामनाः प्रकल्पिताः। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अपि अवसरेऽस्मिन् देशस्य सम्पूर्ण वैज्ञानिकवर्गेभ्यः अभियन्त्री समुदायेभ्यश्च शुभकामनां प्रदत्तवती। एकस्मिन् सामाजिकान्तर्जालिक सन्देशे सा प्रोक्तवती यत् इयमुपलब्धिः चन्द्रयान चतुर्थे अन्तरिक्षस्थानकेषु गगनयानादिषु च अभियानेषु मार्गं प्रशस्तीकरिष्यति। अस्याः उपलब्धेः प्रशंसां कुर्वन् प्रधानमन्त्री नरेन्द्र मोदी सामाजिकान्तर्जालिक सन्देशे प्रोक्तवान् यत् देशस्य अन्तरिक्षसम्बद्ध अभियानेभ्यः अयं महत्वपूर्ण पदक्षेपः वर्तते। केन्द्रीय विज्ञान एवं प्रौद्योगिक राज्यमन्त्रिणा जितेन्द्र सिंहेन सबलं प्रोदीरितं यत् इयं पूर्णतया स्वदेशी भारतीय डॉकिंग प्रणालिः वर्तते। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य राष्ट्रपति भवने सिंगापुरस्य राष्ट्रपतेः थर्मन षण्मुगरत्नम इत्यस्य औपचारिकं स्वागतं विहितवती। अवसरेऽस्मिन् प्रधानमन्त्री नरेन्द्र मोदी इत्येषः अपि तत्र उपस्थितः आसीत्। अत्रावसरे वार्ताहरैः सह संवादकाले राष्ट्रपतिना षण्मुगरत्नम इत्यमुना कथितं यत् भारत सिंगापुर देशयोः व्यापक रणनीतिक सहभागिता नवीनपथि वर्तते, यस्य उद्घोषणा गतवर्षस्य सितम्बर मासे प्रधानमन्त्रिणा नरेन्द्र मोदिना कृता आसीत्। तेन इदमपि प्रकाशितं यत् उभावपि देशौ प्रविधिक्षेत्रे नवीन रहस्यानाम् उद्घाटनार्थम् अन्वेषणरतौ स्तः। राष्ट्रपतिना थर्मन इत्यमुना एतदपि उल्लेखितं यत् 65-19 वर्षे भारतदेशः सिंगापुर देशस्य स्वतन्त्रतायै मान्यताप्रदातृषु देशेषु अन्यतमः आसीत्। India was one of the first few countries to recognize Singapore's independence in 1965, and since then our relationship has grown
by bound. It's a natural partnership between a small country, Singapore, and a very large country, India. But we found ways to cooperate in ways that are mutual interest in a whole range of areas. Our business relationships are thriving. In fact, Singapore is the largest investor in India for many years now. Our defense relationship is strong. Our relationship in skilling has been very active in recent years, and it continues to grow. सिंगापुर देशस्य राष्ट्रपतिः महात्मा गान्धिने श्रद्धाञ्जलिं समर्पणाय राजघाटम् अपि गतवान्। राष्ट्रपतिः षण्मुगरत्नं 5 दिवसीय भारत यात्रायां वर्तते। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि समुपलब्धो भविष्यति। भारतेन गजायां बन्धकानां मुक्तेः युद्धविरामस्य च घोषणायाः स्वागतं कृतम्। विदेशमन्त्रालयेन एकस्मिन् वक्तव्ये उक्तं यत् एतेन निर्णयेन गजावासिनां कृते मानवीय सहायतायाः सुरक्षायाः निरन्तरतया आपूर्तिः भविष्यति। गजायां युद्धविरामस्य बन्धकविमोचनस्य च विषये सहमतिः इस्राएल हमास देशयोः मध्ये रविवासरे आरभ्यते। एषा चर्चा 42 दिवसं यावत् प्रचलिष्यति। सर्वकारेण समारम्भिता तस्याः स्टार्टअप इंडिया योजनायाः 9 वर्षाणि पूर्णानि समभवन्। अस्याः योजनायाः उद्देश्यानि तावत् स्टार्टअप संस्कृतेः संवर्धनं, देशे नवाचारस्य उद्यमितायाः दृढीकरणं तथैव समावेशी पारिस्थितिकी तन्त्रस्य च निर्माणम् इत्येतानि सन्ति। अवसरेऽस्मिन् एकस्मिन् सामाजिकान्तर्जालिक सन्देशे प्रधानमन्त्री नरेन्द्र मोदी अकथयत् यत् विगतेषु 9 वर्षेषु अनेन कार्यक्रमेण असंख्य युवकानां सशक्तीकरणं विहितम्। तथैव तेषां विचाराः सफल स्टार्टअप रूपेण परिवर्तिताः। तेनोदीरितं यत् सर्वकारेण स्वनीतिमाध्यमेन व्यापारकरणे सारल्यम् इत्यस्योपरि ध्यानं केन्द्रीकृतम्। तेन कथितं यत् सर्वकारः सक्रियरूपेण नवाचारस्य उष्मायन केन्द्राणां च संवर्धनं कुर्वन्नस्ति, येन देशस्य युवानः सशक्ताः भवेयुः। श्रीमोदिना सबलं प्रोदीरितं यत् स्टार्टअप इंडिया कार्यक्रमस्य साफल्येन दृश्यते यत् अद्य देशः गतिशीलः, आत्मविश्वासी, भविष्योन्मुखी च वर्तते। 10 राष्ट्रेभ्यः आगतानां 21 सदस्यीय प्रतिनिधिमण्डलेन अद्य प्रयागराजस्थे त्रिवेणी संगमस्थले पवित्र महाकुम्भावसरे पवित्रावगाहनं विहितम्। अवसरेऽस्मिन् तैः उदग्रयानमाध्यमेन महाकुम्भक्षेत्रस्य दृश्यम् आलोकितम्। विदेशमन्त्रालयेन आमन्त्रितम् इदं प्रतिनिधिमण्डलं गतदिने अत्र सम्प्राप्तवान्। न्यायाधीशेन विनोदचन्द्रन इत्यनेन अद्य सर्वोच्चन्यायालयस्य न्यायाधीशरूपेण शपथग्रहणं कृतम्। भारतस्य मुख्यन्यायाधीशः संजीव खन्ना न्यायमूर्ति चन्दन इत्यस्मै पदस्य शपथग्रहणं कारितवान्। सर्वोच्चन्यायालयस्य एकस्य दलस्य अनुशंसया सोमवासरे केन्द्रेण पटना उच्च न्यायालयस्य मुख्यन्यायाधीशस्य न्यायाधीश चन्द्रन वर्यस्य सर्वोच्चन्यायालये नियुक्तिः स्वीकृता। न्यायमूर्तिः चन्द्रन इत्येषः केरल उच्चन्यायालये न्यायाधीशत्वेन अपि आसीत्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः श्वः राष्ट्रपतिभवने 24,अधिक-2000 राष्ट्रिय क्रीडा पुरस्कारं प्रदास्यति। विश्वचतुरंगविजेता डी गुकेशः पेरिस ओलम्पिक क्रीडायां पदकद्वयं विजेत्री मनुभाकरः, भारतीय हॉकीति दलस्य दलनायकः हरमनप्रीत सिंहः अपि च पेरिस पैरालम्पिक क्रीडायां स्वर्णपदक विजेता प्रवीणकुमारः च मेजर ध्यानचंद क्रीडारत्न पुरस्कारेण सम्मानितः भविष्यति। पुरस्कारोऽयं विगतेषु 4 वर्षेषु कस्यापि क्रीडकेन क्रीडायाः क्षेत्रे कृतोत्कृष्टप्रदर्शनाय प्रदीयते। अद्य प्रातः दिल्ली नगरस्य राष्ट्रिय राजधानी क्षेत्रस्य च केषुचित् भागेषु निम्नवृष्टिः अभवत्, येन तापमाने महती न्यूनता गता। सम्पूर्णे क्षेत्रे दृश्यतायां च परिष्कारोऽपि अभवत्। ऑस्ट्रेलिया देशस्य ओपन टेनिस क्रीडायां भारतस्य एन श्रीराम बालाजी स्वकीयस्य मैक्सिकन सहयोगिना मिगुएल एंजेल रेस वरेला इत्यनेन साकं पुरुषयुगलस्य द्वितीये पर्याये प्रविष्टवान्। प्रतियोगितायां बालाजी इत्येषः एकाकी एव भारतीय क्रीडकः अवशिष्टः अस्ति इति वार्ताः।